ध्यानं ध्यायेत् रत्नपीठे सुकलकपटितं शृण्वतीं श्यामलाङ्गीं न्यस्तेकाङ्घ्रिसरोजे शशिकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसत् चूलिकां रक्तवस्त्रां मातङ्गीं सिङ्कपत्रां मधुमदविवसां चित्रकोद्भासि भालाम् आराध्यमातः चरणाम्बुजे ते ब्रह्मादयो विस्तृतकीर्तमायुः अन्ये परं विभवं मुनीन्द्राः परां श्रियं भक्तिपरेण चान्ये नमामि देवीं नवचन्द्रमौलेः मातङ्गिनी चन्द्रकलावतंसाम् अम्नाय प्राप्ति प्रतिपादितार्थं प्रबोधयन्तीं प्रियमादरेण विनम्रदेवस्थिरमौलिरत्नैः विराजितं ते चरणारविन्दम् आकृत्रिमाणां वचसां विशुक्लां पदां पदं शिक्षितनूपुराभ्यां कृतार्दयन्तीं पदवीं पदाभ्याम् आस्पालयन्तीं कलवल्लकीं तां मातङ्गिनीं सदृदयां धिनोमि लीलां सुखां शुद्धनितम्बबिम्बाम् तालीदलेनार्पितकर्णभूषां माध्वीमदोद्घूर्णितनेत्रपद्मां घनस्तनीं शम्भुवधूं नमामि तटिल्लताकान्तिमनर्घ्यभूषां चिरेण लक्ष्म्या नवरोमराध्या स्मरामि भक्त्या जगतामधीशे वलित्रयाढ्यं तममध्यमम्बा नीलोत्पलां सुश्रियमावहन्तं काञ्च्याकटाक्षैः कमलाकराणां कदम्बमालाञ्चितकेशपाशं मातङ्गकन्ये हृदि भावयामि ध्यायेऽहमारक्तकपोलबिम्बं बिम्बाधरं न्यस्तललामरम्यमालोल लीलालकामायताक्षं मन्दस्मितं ते वदनं महेशी स्तुवेन्वहं शङ्करधर्मपत्नी मातङ्गिनीं वागधिदेवतां तां स्तुवन्ति ये भक्तियुता मनुष्याः परां श्रियं नित्यमुपाश्रयन्ति परत्र कैलासतले वसन्ति।